सुदेवाय चतुर्थ स्कंध अथ द्वांश्याय मैत्रेय उवाच जनेशन पृथुम पृथुल विक्रम तत्रोपजगमुर्मुनयच्च सूर्यवरचस सिद्धे सिद्धेश्वरन राजा व्योमनो वतर लोकान पापान कुर्वत्या सानुगो चष्ट लक्षितान तद् प्रत्यादित सूर्योथितः स सदस्यानुगो वैण्य इन्द्रियेशो गुणानिव गौरवाद्यन्त्रितः सभ्यः प्रश्रया नतकन्धरः विधिवत् पूजयाञ्चक्रे गृहीताध्यर्हणाशनान् तत्पादशौच तत्र शीलवतां वृत्त माचरन् मानयन्निव हाटकासन आसीनान् स्वधिष्णेष्विव पावकान् प्रीतः प्राहभवाग्रजान् पृथुरुवाच आचा, अहो आचरितं किं मे मंगल मंगलायना वो दर्शन ह्यास दुर्दशि कि दुर्लभतर मिहलोक पर विप्रा प्रसीद्ति शिवो विष्णुश्चाग नय वाला क्षयते लोको लोकान पर्यटतोपियान यथा सर्वदृशं सर्व आत्मनाम येस्य हेतवः अधनापिते धन्याः साधवो गृहमेधीनः यद् गृह हर्य हरयाम्बु तृणभूमिस्रावरा व्यालयद्रुमा वैतेक्ताखिल यदृहस्तीर्थ पदीय पादतीर्थ विवर्जितागत वो दुजश्रेष्ठा य्रता मुक्षव चरान्ति श्रद्धया धीरा बाला एव बृहन्ति च कचिन्नाह कुसलम नाथा इन्द्रियार्थार्थ वेदीनाम व्यसना वाप येतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुसल प्रसना आत्मरामे सुनेस्यते कुसला कुसला यत्र न संति मतिवृत्तयः तदहं कृत विश्रम्भः सुहृदो वस्तपस्विनाम संप्रिच्छे भवेत अस्मिन् क्षेमः केन जसा भवेत् व्यक्तमात्मवतामात्मा भगवानात्मभावनः स्वानामनुग्रहाये मां सिद्धरूपी चर त्यजः मैत्रेय उवाच पृथोस्तत्सूक्तमाकर्ण्य सारं सुष्ठुमितं मधु स्मयम प्रीत्या कुमार प्रत्युवाच सनत्कुम साधुपृष्ठ महाराज सर्वूतहितात्मता विदुषा चापी साधूनातिदृशी सङ्गमः खलु मुभये मुभयेषां च सम्मतः यत्सम्भाषणसम्प्रशनः सर्वेषां वितनोतिषाम् अस्त्येव राजन् भवतो मधुद्विषः बादार गुणानुवादने रतिर्दुरापा विधुनोति नहिष्ठिकी कामम कसायम मलमंतरात्मनः शास्त्रे स्वियाने वसुनिष्टो दृणाम क्षेमास्य सदृक्विमृशेषु हेतुः असङ्ग आत्मा व्यतिरिक्त आत्मनि दृढारतिर्ब्रह्मणि निर्गुणे चया शास्त्रया भगवद्धर्मचर्यया जिज्ञासयाध्यात्मिकयोगनिष्ठया योगे स्वरूपासनया च नित्यं पुण्याश्रवः कथया पुण्यया च अर्थेन्द्रियारामसगोष्ठ्यतृष्णया तत्सम माता नाम परिग्रहणा च विवेक तरुच्य परितोषयात्मन विना हरे गुणपीयूषपानं अहिंसाया पारमहंस्यचर्यया स्मृत्या मुकुन्दा चरिताग्र्यसिधुना यमैरकामैर्नियमैश्चाप्यनिन्दया निरीहया द्वन्द्वतिक्षया च हरेर्मुहुस्तात्परकर्णपूर गुणाभिधानेन विजृम्भमानया भक्त्या ह्यसङ्गः सदशात्यनात्मनि स्यान्निर्गुणे ब्रह्मणि चाञ्जसारतिः यदारतिर ब्रह्म भाणि नयष्टिकी पुमा नाचार्यवान ज्ञान विराग रंगहसा दहात्य वीर्यम हृदयम जीवकोषम पञ्चात्मकम योनिमिवोतितोग्निहि

आत्मानमिन्द्रियार्थं च परं यदुभयोरपि सत्याशय उपाधौ वै पुमान् पश्यति नान्यदा निमित्ते सति सर्वत्र जलादावपि पुरुषः आत्मनश्च परस्यापि भिदां पश्यति नान्यदा इन्द्रियैर्विषयाकृष्टै राक्षिप्तं ध्यायतां मनः चेतनां हरते बुद्धेः स्तम्भस्तोयमिव ह्रदात् भ्रशत्यनुस्मृतिश्चित्तं ज्ञानभ्रंशः स्मृतिक्षये तदम कवय प्रहु राप नवत्मन नाथ परतरो लोक पुस स्वाथव्यतिम यद्य प्रेयस्वत्म अर्थेन्द्रियार्था अर्थेन्द्रियाध्यानम सर्वार्थापह नवो नृणां भ्रंसितो ज्ञानविज्ञानात् येना विशति मुख्यताम् न कुर्यात् कर्हि चित्सङ्गं तमस्ति भ्रंतिरिषुः धर्मार्थकाममोक्षाणां यदत्यन्तविघातकम् तत्रापि मोक्ष एवार्थ आत्यन्तिकतयेष्यते त्रैवर्ग्योऽर्थो यतो नित्यं कृतान्तभयसंयुतः परे वरे च ये भावा गुणव्यतिकरादनु न तेषां विद्यते क्षेम मीषविध्वंसिताशिसां तत्त्वं नरेन्द्रजगतामथतस्थुषां च देहेन्द्रिया सुधिषणात्मभिरावृतानां यः क्षेत्रवित्तपतया हृदेस्वी प्रत्याचकास्ति भगवान भगवान् वे सोस्मी यस्द सद सदात्मतया विभाति माया विवेक विधुतेश सृजिवा हि बुद्धिः तं नित्यमुक्तपरिशुद्धविबुद्धतत्वं प्रत्यूढकर्मकलिलाप्रकृतिं यत्पादपङ्कजपलासविलासभक्त्या कर्माशयं ग्रथितमूद् ग्रथयन्ति सन्तः तद्वन्नरिक्तमतयो यतयोऽपि रुद्ध श्रोतो गणास्तमरणं भजवासुदेवम् कृच्छ्रो महानवार्णवमाप्लवेशां शर्वार्गनाक्रमसुखेनसन्ति त्वं हरेर्भगवतो भजनीयमङ्घ्रिं कृत्वोडुपं व्यसनमुतरदुस्तरार्णम् मैत्रेय उवाच स एवं ब्रह्मपुत्रेण कुमारेणात्ममेधसा दर्शितामगति सम्य प्रशस्ोवाच तृप राजजोवाच क्रो मे अनुग्रह पूर्व हरिर्ताकंपीना तमयु ब्रम्मण भगवान निषादीत का भगवद्भृ साधुष्टि में मात्मना सह कि ददे प्राणसुता ब्रम्मण गृहा सपरीच्छद राज्यम बलमी कोश इति सर्वम निवेदितम् च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्रविदरहति समेव ब्राह्मणो भुन्ते स्वमवस्ते स्वमददाति च तस्यैवानुग्रहेणान्नं भुञ्जते क्षत्रियादयः यैरीदृशि भगवतो गतिरात्मवाद एकान्ततो निगमिभिः प्रतिपादिता नः तो्यद भ्रकुण स्वृतेन निति कौतिनोदात्र मैत्रेय उवाच त आत्मयोगपत आदिराजन पूजिता शीलं तदीयं संसन्तः खे भूवन्मिषतां नृणां वैन्यस्तु धुर्यो महतां संस्थित्याध्यात्मशिक्षया आप्तकाममिवात्मानं मे न आत्मन्यवस्थितः कर्माणि च यथा यथा देशं यथा बलं यथोचितं यथा वित्तमकरोद्ब्रह्मसात्कृतं फलं ब्रह्मणि विन्यस्य निर्विसङ्गः समाहितः कर्माध्यक्षं च मन्वान् आत्मानं प्रकृतेः परम् गृहेषु वर्तमानोऽपि ससाम्राज्यश्रियान्वितः न सज्जतेन्द्रियार्थेषु निरहंमतिरर्कवाद् एवमध्यात्मयोगेन कर्माण्यनुसमाचरन् पुत्रानुत्पादयामास पंचाचिष्यात्मसमता धूम्र केश हरियक्षम द्रविणमृक लोकपाला दधारईक पृथुर्गुण गोपीथा जगत्सृष्टे काले स्वेच्युतामक स्वे मनोवाग्वृत्ति सौम्य गुण संरंजयन प्रजा राजजेत्य इवा सोमराजइवापर सूर्यवद विसृजन गृहण प्रतप्च भुव वसु दुर्धरशस्तेजसे महेन्द्र इव दुर्जयः तितिक्षया धरित्रीव द्यौरिवाभीष्टदो नृणां वर्षति स्म यथा कामं परजन्य इव तर्पयन् समुद्र इव दुर्बोधः सत्त्वेनाचलराडिव धर्मरादि व शिक्षाया माश्चर्ये हिमवानिवा कुबेरैव गुप्तार्थो वरुणो यथा मातरिस्वे व सर्व आत्मा बलेन सह सौजसा अभिसैह देवो भगवान भूतरादिवा दर्पइव सौंदर्य मनस्वी मृगराडि वात्सल्ये मनुवंद्रीण प्रभुनज आत्मवत्वे स्वयं हरिः भक्त गोगुरु विप्रेशु विश्वक्सेनानुवर्तिषु ह्रियाप्रश्रयशीलाभ्या मात्मतुल्यः परोद्यमे कीर्त्योर्ध्वगितया पुम्भिस्त्रैलोक्ये तत्र तत्र प्रविष्टः कर्णरन्ध्रेषु स्त्रीणां रामः सतामिव ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते द्वाविंशोऽध्यायः श्रीकृष्णार्पणमस्तु